जय श्री कृष्ण। मैं दीप्ति हेड़ा नांदेड़ गीता ओलंपियाड 2025 के लिए गीता जी के चौथे अध्याय का सस्वर पठन कर रही हूँ। जय श्री कृष्ण। वसुदेव सुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वन्दे जगद्गुरुं ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्नवने प्राह मनुरीक्ष्वाकवे ब्रवीत। एवं पराम्परा प्राप्तम् इमं राजर्षयो विदु सकाले नेह महता योगो नष्टा परं तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हेतदुत्तमम्। अर्जुन उवाच अपरं भवन्तो परं जन्म विवस्वतः कथमेतद्विजानीयां त्वन्मादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव च अर्जुन चान्यहं वेद सर्वाणि न त्वं वेत्थ परं तप। अजोऽपि सन्न्यवेयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्म मायया। यदा यदा हि धर्मस्य ग्लानिर्भवत् भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया मामुपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागता। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्वानुवर्तन्ते मनुष्यां पार्थ सर्वेषां काङ्क्षन्ता कर्मणां सिद्धिं यजन्त इह देवता। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्ट्यं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यर्कर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां यो विजानाति कर्मभिर्न सबध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरुत कर्मेव तस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहितः तत्ते कर्म प्रवक्ष्यामि यज्जात्वा मोक्षस्य शुभात्। कर्मणो ह्यपि बोद्धवं च विकर्मणः अकर्मणश्च बोद्धवं गहना कर्मणो गति। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिर्मान्मनुष्येषु स युक्ता कृत्स्ने कर्मकृत। यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधा। त्यक्त्वा कर्मफलासक्तं नित्यतृप्तो निराश्रया कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सा। निराशीर्यतचित्तात्मा त्यक्त्य सर्वपरिग्रहा शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समःसिद्धावसिद्धो च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य ज्ञानावसीतचेतसा यज्ञायाचरता कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनां पर्युपासते ब्रह्माग्रावपरे यज्ञं यज्ञेनैवोपजुह्यति। श्रोत्राणीन्द्रियाण्यन्ये संयमाग्निषु जुह्यति शब्दादि वीणान्यन् इन्द्रियाग्निषु जुह्यति।
सर्वानिन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्यति ज्ञानदीपिते द्रव्ययज्ञास्तपोयज्ञा योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशिता व्रता अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानगतिं रुद्ध्वां प्राणायामपरायणा अपरे नियताहारा प्राणान् प्राणेषु जुह्यति सर्वेऽप्येते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्त्ययज्ञस्य कुन्तोऽन्यकुरु सत्तमः एवं बहुविज्ञा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धि ताः सर्वान् एवं ज्ञात्वा विमोक्ष्यसे। श्रेयान् द्रव्यमयाद्य ज्ञानयज्ञः परं तप सर्वः कर्माखिलं प्रापार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञानं ज्ञानिनः स्वत्वदर्शिनः यज्जात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेद्धांसि समिद्भिर्यो भस्म साकृतेऽर्जुन ज्ञानाग्नि सर्वकर्माणि भस्म साकुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धा कालनित्मानि विन्दति श्रद्धान्वान् लभ्यते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचैरेणाधिगच्छति अज्ञश्च श्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसन्निच्छ संशयम् आत्मवन्तं न कर्माणि निबन्धन्ति धनञ्जय तस्माद्ज्ञानसम्भूतं रुस्थं ज्ञानसिनात्मनः चित्त्वेव ननं संशयं योगम् अतिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। हरये नमः हरये नमः हरये नमः। श्रीकृष्णार्पणमस्तु।